श्री त्रिपुरभैरवी स्तोत्रम्। श्रीभैरवोवाच ब्रह्मादयस्तुतिशतैरपि सूक्ष्मरूपं जानन्ति नैव जगदादिमनादिमूर्तिं तस्मादमुं कुचनतां नवकुङ्कुमास्यां स्थूलां स्तुवे सकलवाङ्मय मातृभूतां सद्यः समुद्यतसहस्रदिवाकराभां विद्याक्षसूत्रवरदाभय चिह्नहस्तां नेत्रोत्पलैस्त्रिभिरलङ्कृतवक्त्रपद्मां त्वां तारहाररुचिरां त्रिपुरां भजामः सिन्दूरपूरुरुचिरां कुचभारनम्रां जन्मान्तरेषु कृतपुण्यफलैकगम्याम् अन्योन्यभेदकलहाकुलमानभेदैर्जानन्ति किञ्चिदधियस्तवरूपमन्ये स्थूलां वदन्ति मुनयः श्रुतयो गृह्णन्ति सूक्ष्मां वदन्ति वचसामधिवासमन्ये त्वां मूलमाहुरपरे जगतां भवानी मन्यामहे वयमपारकृपाम्बुराशिं चन्द्रावतं कलितां शरदिन्दुशुभ्रां पञ्चाशदक्षरमयीं हृदि भावयन्तीं त्वां पुस्तकञ्च पटीममृताढ्यकुम्भां व्याख्याञ्च हस्तकमलैर्दधतीं त्रिनेत्रां शम्भुस्त्वमद्रितनया कलितार्धभागो विष्णुस्त्वमम्ब कमला परिणद्वदेह पद्योद्भवस्त्वन्मसि वागदिवासभूमिर्येषां क्रियाञ्च जगति त्रिपुरे त्वमेव आश्रित्य वाग्भवां चतुरपराधीन् भावान् पदातु विहितान् समुदारयन्तीं कालादिभिञ्चकरणैः परदेवतां त्वां संविन्मयीं हृदि कदापि न विस्मरामि आकृत्य वायुमभिजित्य च वैरिषट्कम् आलोक्य निश्चलधिया निजनासिकाग्रं ध्यायन्ति मूर्तिकलितेन्दुकलावतंसं त्वद्रूपमम्बकृतिनस्तरुणार्कमित्रं त्वं प्राप्य मन्मथरिपोर्वरपुरुद्धभागं सृष्टिं करोषि जगतामिति वेदवादः सत्यन्तदद्रितनये जगदेकमातः नो चेदशेषजगतः स्थितिरेव न स्यात् पूजां विधाय कुसुमै सुरपादपानां पीठे तवाम्ब कनकाचलकन्दरेषु गायन्ति सिद्धवनिताः सह किन्नरीभिः रास्वादितामृतरसारुणपद्मनेत्राः विद्युद्विलासवपुषः श्रियमावहन्तीं यान्तीं मुमांस्वभवनाञ्चि वराजदानीं सौन्दर्यमार्गकमलानि चकासयन्तीं देवीं भजेत परमामृतस्निग्धगात्रम् आनन्दजन्मभवनं भवनं श्रुतीनां चैतन्यमात्रतनुमम्ब तवाश्रयामि ब्रह्मेश विष्णुभिरुपासितपादपद्मं सौभाग्यजन्मवसतिं त्रिपुरे यतावत् सर्वार्थभाविभुवनं सृजतीन्दुरूपा यातिर्द्विभर्ति पुनरर्क तनुष्वशक्त्या ब्रह्मात्काहरितं सकलं युगान्ते तां शारदां मनसि जातु न विस्मरामि नारायणानीति नरकार्णवतारिणीति गौरीति केदशमनीति सरस्वतीति ज्ञानप्रदेति नयनत्रयभूषितेति त्वामद्रिराजतनये विबुधा पदन्ति येस्तु वन्ति जगन्मातः श्लोकैर्द्वादशाभिक्रमात् त्वामनुप्राप्य वाक्सिद्धिं प्राप्नुस्ते पराश्रियम् इति ते कथितं देवी पञ्चाङ्गं भैरवीमयं गुह्याद्गोप्यतमङ्गोप्यं गोपनीयं स्वयोनिवत् श्रीरुद्रयामाले उमामहेश्वरसंवादे पञ्चाखड्गखण्डनिरूपणे श्रीभैरवीस्तोत्रम्।